वागर्थ प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। सर्वेभ्यः अत्र सम्मिलितेभ्यः ज्येष्ठेभ्यः श्रेष्ठेभ्यः सर्वेभ्यः अपि सादरप्रणामाः। संस्कृतोत्सवस्य अङ्गतया वयमत्र सम्मिलिताः स्मः। अहं यद्वक्तव्यं तत् संस्कृतेन एव वक्तुं प्रयत्नं करोमि। गणितस्य विषयः अस्ति, अनिवार्यतया कदाचित् आङ्ग्लभाषायाः अपि कदाचित् आगच्छेयुः। वयं जानीमः एव यत् प्रथमगणकयन्त्रं यद् निर्मितं तद् कियद् लघुसामर्थ्ययुतम् आसीत्, अनन्तरं महान्तं प्रकोष्ठं तत् पूरयति स्म लघुसामर्थ्यमितं चेदपि। वयं दृश्यमाध्यमेषु चित्रं वा दृष्टवन्तः एव भवामः। एषु दिनेषु हस्ते एव एकं गणकयन्त्रम् अस्माकं नृत्यति। तद् तस्य प्रथमगणकयन्त्रस्य लक्षाधिक गुणितसामर्थ्ययुक्तमस्ति मोबैल् इति वयं वदामः। बालाः अपि इदानीं क्रीडनकरूपेण तद् तस्य उपयोगं कुर्वन्तस्सन्ति। एतत् सर्वं विज्ञानक्षेत्रे तस्य मुख्य अङ्गभूते गणितक्षेत्रे च प्रवर्तमान निरन्तरं जायमानस्य अन्वेषणस्य आविष्कारस्य अभिवर्धनस्य च प्रभावः, रिसर्च् अण्ड् डेवलप्मेण्ट् इति यद्वयं वदामः। एतद् सर्वम् एतादृश आविष्काराः गणितक्षेत्रे गणितप्रक्रियानां वा भवतु अथवा विज्ञानसिद्धान्तानां वा भवतु, ये आविष्काराः भवन्ति तत् ते प्रथमतः केन आरब्धं, किमर्थं तस्य आवश्यकता अभवत्, अनन्तरं तस्य अभिवर्धनं कथं जातम् इत्येतादृशः इतिहासः इति वा वक्तुं शक्यते। बहु रोचकः भवति, अत्यन्त आवश्यकः अपि तस्य तादृशविषयाणां ज्ञानं। बैनरी नम्बर् सिस्टम् इति यद् वदामः वयं, द्विमानगणितपद्धतिः इति, या च गणकयन्त्रस्य मातृभाषा एव वर्तते। गणकयन्त्रं तु केवलं बैनरी नम्बर्स् अवगन्तुं शक्नोति, न कामपि अन्यां भाषां। तत् अतीपूर्वं कश्चित् अस्मदीयः अस्मद्देशीयः एव कश्चित् महर्षिः तस्य इदं प्रथमतया उपयोगं कृतवान्। तस्य द्विमानपद्धतेः गणितस्य प्रक्रियाः बह्व्यः निरूपितवान् सः, इत्येषः अस्माकं गर्वस्य विषयः। तस्य महर्षेः नाम पिङ्गलः इति। तेन रचितं शास्त्रं यत्र एतद् द्विमानपद्धतिः गणितपद्धतिः निरूपिता अस्ति सा तद् शास्त्रं छन्दःशास्त्रम् इति वयं वदामः। प्रथमं छन्दः नाम किम् इति किञ्चित् पश्यामः। अहं व्युत्पत्तिं प्रति सर्वं न गच्छामि। छन्दः इत्यस्य वेदाः इत्यपि तात्पर्यम् अस्ति, वेदः इत्यपि। भगवद्गीतायाः 15 अध्यायस्य प्रथमः श्लोकः एवं वर्तते, श्रीकृष्णेन उक्ता, ऊर्ध्वमूलमधशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् इति। तत्र छन्दांसि इति यदागच्छति तस्य अर्थः वेदः, वेदाः इति। किन्तु अत्र छन्दः इति शब्देन वयं वृत्तम् इति तात्पर्यस्य निर्देशनं कुर्मः। वृत्तम् अथवा गतिः, यत्किमपि पद्यं भवतु तद् तस्य गेयता एतेन छन्दसा आगच्छति। तस्य गतिः, ताळ, लय इति सर्वं यद् वयं वदामः तद् तत् पद्यं छन्दोबद्धम् अस्ति चेदेव एतत् सम्भवति, तद् गतिः वा लयः वा शक्यते। एतत् छन्दः अतः अत्र छन्दः इत्यस्यार्थः वृत्तं, गतिः एवम् अर्थः भवति। एतत् छन्दः एकं वेदाङ्गं वर्तते। वेदस्य 6 अङ्गाः भवन्ति, वयं जानीमः एव, शिक्षा, व्याकरणं, छन्दो, निरुक्तं, ज्योतिषं तथा कल्पः इत्येति 6 अङ्गानि वेदस्याहुर्मनीषिणः इति। तत्र अनन्तरं छन्दः इत्येतद् पादः, वेदः इत्येकः कश्चन पुरुषाकृतिः, मनुष्याकृतिः इति चिन्तयामः चेत्
छन्दः पादौ तु वेदानाम् इति भगवान् पाणिनिमहर्षिः स्वस्य शिक्षाशास्त्रे उक्तवान् अस्ति. पाणिनीयशिक्षा इति ग्रन्थे छन्दः पादौ तु वेदानां हस्तौ कल्पोऽथ पठ्यते एवं गच्छति. एतेन छन्दस्य छन्दसां प्रामुख्यं सिद्धमेव भवति. पुनः वक्तव्यं नास्ति, यतः कस्यचित् मनुष्यस्य पादाः न भवन्ति चेत् तस्य पङ्गुत्वं सिद्ध्यति, पङ्गुः गतिः न भवति, वृत्तं नास्ति. एवं यथा पूर्वमुक्तं, छन्दश्शास्त्रस्य आद्यः प्रवर्तकः भगवान् पिङ्गलाचार्यः. तस्य कालः प्रायः क्रिस्तात् पूर्वं द्वितीयशतमानतः तृतीयशतमानं वा द्वितीयशतमानं वा तत् मध्ये भवति इति एकम् एस्टिमेट् कृतमस्ति, ऊहः कृतः अस्ति. सः पाणिनेः समकालीनः इति वदन्ति, पाणिनेः अनुजः इत्यपि केचन वदन्ति, स्वयं पाणिनिः एव पिङ्गलः इति नाम्नापि प्रख्यातः इत्यपि वदन्ति. केचन पतञ्जलिमहर्षिः यः अस्ति योगसूत्राणां रचयिता, सः एव पिङ्गलः इत्यपि वदन्ति. एते सर्वे बहवः ऊहाः सन्ति. तदास्तां नाम पिङ्गलाचार्येण रचितम् एतत् छन्दश्शास्त्रं सूत्रैः बद्धमस्ति. यथा पाणिनेः अष्टाध्यायी अस्ति, तथैव पिङ्गलस्य छन्दश्शास्त्रं सूत्राणि तत्र ग्रन्थे लिखितानि सन्ति. तत्र आहत्य 90 सूत्राणि अष्टसु अध्यायेषु विभक्तानि सन्ति, अष्ट अध्यायाः सन्ति अत्रापि पिङ्गलस्य छन्दश्शास्त्रे अपि. अतः एषा एतदपि अष्टाध्यायी इति वक्तुं शक्नुमः वयम्. अत्र सः पिङ्गलमहर्षिः बहून् विषयान् निरूपितवान् अस्ति. गणाः कस्यापि पद्यस्य गणविभागः कथं, तत्सर्वं वक्ष्यते अग्रे अत्रैव. अनन्तरं वेदेषु उपयुक्तानां छन्दसां विषये, गायत्री स्यात्, तत्र गायत्र्यामपि पुनः निचृत् गायत्री सर्वं बहु सन्ति, त्रिष्टुप् एवं सर्वं, तेषां विषये तेषां लक्षणानि सर्वम् उक्तवान् अस्ति. अनन्तरं लौकिकवृत्तानां विषये, शालिनी, मालिनी, श्रद्धरा, वसन्ततिलक, बहूनि वृत्तानि सन्ति कालिदासाद्यैः महाकविभिः, तानि उपयुज्य पद्यानि सर्वं रचितानि सन्ति. एतेषां विषये सः निरूपयति, लक्षणानि वदति. अग्रे अष्टमे अध्याये अन्तिम षोडशसूत्राणि सूत्रेषु सः काश्चन गणितप्रक्रियाः निरूपयति, तान् प्रत्ययाः इति वदामः वयं. ताः गणितप्रक्रियाः प्रत्ययशब्देन निर्दिश्यन्ते ते. तानि अद्य मुख्यतया मया अद्य अत्र प्रस्तोतुं प्रयत्नः क्रियते. एवम् अस्ति पिङ्गलाचार्यस्य छन्दशास्त्रम्, एवं निबद्धमस्ति. पिङ्गलाचार्यस्य छन्दशास्त्रस्य कृते हलायुधः स्वकीयां वृत्तिं रचितवान् अस्ति. वृत्तिः नाम एक्स्प्लेनेशन्, विवरणमिति स्थूलरूपेण वक्तुं शक्नुमः. अनन्तरं हलायुधस्य वृत्तिना एव तद् प्रायशः पिङ्गलसूत्राणि अवगन्तुं न शक्नुमः, नो चेत् क्लिष्टकरमेव भवेत् सूत्राणाम् अवगमनं. तदनन्तरं छन्दश्शास्त्रस्य अभिवर्धनं बहुधा जातं. भरतमुनेः नाट्यशास्त्रे अपि छन्दसां विषये एकः अध्यायः वर्तते, सङ्गीतशास्त्रे अपि वर्तते. शार्ङ्गधरः, विरहाङ्कः, एते सर्वे छन्दश्शास्त्रस्य विषये ग्रन्थान् लिखितवन्तः सन्ति. अग्रे केदारभट्टः इति एकः वृत्तरत्नाकरः इति ग्रन्थं लिखितवान् अस्ति. एषः वृत्तरत्नाकरः तु बहु प्रसिद्धः. इदानीं संस्कृतविद्यालयेषु विश्वविद्यालयेषु सर्वत्र एतदेव सिलबस् रूपेण पाठ्यते. एतत् परिष्कृतरूपम् इत्यपि वक्तुं शक्नुमः पिङ्गलछन्दश्शास्त्रस्य. पिङ्गलछन्दश्शास्त्रं सूत्ररूपेण निबद्धमस्ति, एतद् एवं पद्यरूपेण श्लोकेषु निबद्धमस्ति वृत्तरत्नाकरः केदारभट्टस्य. अनन्तरं तस्य केदारभट्टस्य वृत्तरत्नाकरस्य विषये एक्स्प्लेनेशन् किञ्चित् नारायणभट्ट इत्यनेन अपि निरूपितमस्ति. एवं छन्दश्शास्त्रं प्रवृद्धम्. इदानीं वयं गणितप्रक्रियाः यद् अद्य प्रस्तुतिः क्रियते, तदर्थं किञ्चिद् आधारभूत यूनिट्स्, बिल्डिङ्ग् ब्लाक्स् इति वदामः किल, छन्दश्शास्त्रे बिल्डिङ्ग् ब्लाक्सु अक्षराणि अथवा लघु गुरु इति यद् वयं लिखामः ततः आरभ्यन्ते. ततः अपि किञ्चित् गन्तुं प्रयत्नं कुर्मः, अनन्तरं तत्र प्राप्नुमः.
अहम् उदाहरणद्वारा एतत् दर्शयितुं प्रयत्नं करोमि. आरम्भे मया मङ्गलश्लोकः उक्तः, वागर्थाव्यव सम्पृक्तौ इति, तदेव स्वीकृत्य दर्शयामि. वयं सर्वे जानीमः एव यत् एकस्मिन् श्लोके चत्वारः पादाः भवन्ति. अहं प्रथमपादं स्वीकृतवती अस्मि. अत्र दीर्घ वयं सामान्यतः संस्कृतक्षेत्रे गुरु इत्युक्ते एक लैनु, लघु इत्युक्ते एवं च लिखामः. अहं मम सौकर्यार्थम् अद्य गुरु कृते जी इति, लघु कृते यल् इति च लिखामि. चिन्ता नास्ति खलु. वृत्तरत्नाकरे कश्चन श्लोकः अस्ति, लघुगुरु कथं स्थापनीयमिति. सानुस्वारो विसर्गान्तो दीर्घो युक्तपरश्चयः वा पदान्ते त्वसौ वक्रो ज्ञेयः अन्यो मातृको लृजुः इति. कुत्र कुत्र गुरुसंज्ञा स्थापनीया? यत्र यत्र दीर्घाक्षराणि भवन्ति तत्र, अत्र वा कृते, था कृते, अनन्तरं तौ इत्येतदपि दीर्घम् एतद् अनन्तरम् अथवा एतद् अनन्तरं लिखामि. परे संयुक्ताक्षरं वर्तते, तत्रापि गुरुः भवति. अत्र ग इत्येतत् ह्रस्वाक्षरमेव, किन्तु अग्रे ऋत्था इति एकसंयुक्ताक्षरं वर्तते, अतः अत्रापि गुरुः एव भवति. अनन्तरं वा पदान्ते अथवा पादान्ते, पादान्ते विकल्पेन कदाचित् भवति न भवति, गुरुः भवति. अन्यत्र सर्वत्र अत्रापि एकः संयुक्ताक्षरः अग्रे अस्ति, संयुक्ताक्षरम्, अथवा एतदपि गुरुः भवति. अवशिष्टं सर्वं यद् अवशिष्यते तत्सर्वं लघुः भवति. वागर्थाव्यव सम्पृक्तौ एवम् एवं लघुगुरुः स्थाप्यते. अग्रे उदाहरणार्थम् आवश्यकम् इत्यतः अभ्यासार्थमपि अन्यस्य अपि श्लोकस्य स्थापयामः. अन्यः श्लोकः उक्तः मया आरम्भे, योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तामिति, तस्य कृते अपि स्थापयामः. दृश्यते खलु सर्वे? यत्र यत्र दीर्घाक्षरं भवति तत्र सर्वत्र अनन्तरं यत्र संयुक्ताक्षरं अग्रे अस्ति, परे अस्ति, तदपि अनुस्वारयुक्तं विसर्गयुक्तं सर्वमपि गुरुसंज्ञकं भवति. प्रविश्य सत्यं, सत्यं श्य न भवति. योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् एवम् एतत् प्रस्तारलेखनम् इति वदामः. एतत् तस्य श्लोकस्य प्रथमपादः एषः, प्रथमपादः. इदानीम् एतस्य प्रस्तारं स्मरणीयं चेत् कथं? जी जी एल् जी जी इति वा गुरु लघु स्मरणं क्लिष्टकरं. पिङ्गलः किं कृतवान् इत्युक्ते, एतद् त्रयाणां त्रयाणां गणेषु विभक्तवान्. एवं जी जी एल् इति कश्चन एकः गणः, एवं प्रति अक्षरत्रयम् एकः गणः इति. अक्षरत्रयम् अनन्तरं विकल्पद्वयं, गुरुः वा लघुः वा इति आहत्य अष्टविकल्पाः भवन्ति, अष्टगणाः भवन्ति. ते गणाः तद् तेषां स्मरणार्थं कश्चन श्लोकः अस्ति.
आदिमध्यावसानेषु यरता यान्ति लाघवं भजसा गौरवं यान्ति मनौ तु गुरुलाघवम् इति संस्कृतं ये जानन्ति तेषां बहु परिचितं परिचितः एव श्लोकः तदत्र लिखामि अहम् आनुकूल्यार्थं आदिमध्य अवसानेषु यरता यान्ति लाघवम् अवशिष्टं सर्वम् अहं गुरुणा पूरयामि भ ज सा गौरवं यान्ति नाम आदिमध्य अवसानेषु गौरवं यान्ति मनु गुरु सम्पूर्णगुरुः सर्वलघुः इति एवम् अष्टगणाः एतदिदानीं लिखामः चेत् अत्र कः कः गणः इति एतद् तत्र पश्यामः चेत् तगणः भवति एषः भगणः भवति ज ज पुनः गुरु गुरुः एतस्य लक्षणं वृत्तरत्नाकरे एवम् उक्तमस्ति उक्ता वसन्ततिलका तभजा जगौघः इति त भ ज ज गु गु इति गणः आगच्छन्ति चेत् सा वसन्ततिलका इति उक्ता इति वृत्तरत्नाकरस्य सौन्दर्यं नाम यद् लक्षणवाक्यं भवति तद् उदाहरणवाक्यमपि भवति उक्ता योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां समानगतिः भवति उक्ता वसन्ततिलका तभजा जगौघः इति अनन्तरं पाणिनिः एतदेकं स्मरणस्य श्लोकम् उक्तं श्लोकः उक्तः पाणिनिः किञ्चन सूत्रं दत्तवान् इति श्रूयते पाणिनिना दत्तम् इति यं माता राजभानसलगम् इति तदपि संस्कृतछात्राणां चिरपरिचितमेव एवं गणानां एतत् कर्तुं तदपि लिखामि अत्र इदानीम् एतस्य सूत्रस्य वैशिष्ट्यं नाम प्रथम अत्र आहत्य यतः सपर्यन्तम् अक्षराणि सन्ति छन्दसां गणानां नामानि एतावत्पर्यन्तं यतः आरभ्यते तद् तस्य गणस्य निरूपणं डेफिनेशन् य गणः एल् जि जि म गणः इतः एवम् एवम् अग्रपर्यन्तम् एतावत्पर्यन्तमपि गच्छति त गणः चेत् जि जि एल् र जि एल् जि एवं सरलस्मरणार्थम् अत्र अहम् इदानीम् एल् कृते एकम् इति जि कृते ज़ीरो शून्यं स्थापयामि एवम् एतद् पुनः एतेन वयं तद् ट्रिप्लेट्स् इति यद् अष्ट गणाः भवन्ति तत् पुनः प्राप्नुमः तत्रापि स्थापितं चेत् एतत् तत् प्राप्नुमः अष्टगणाः किल यतः सपर्यन्तम् एतत् त्यजन्तु ल ग एतद् त्यक्त्वा यतः सपर्यन्तं वयम् एकस्मिन् वृत्ते लिखामः चेत् कश्चन लेखने दोषः भवति चेत् कृपया वदन्तु
एतद् अस्माकं कम्युनिकेशन् एतद् मध्ये डीप् ब्रेन् सैकल् इति वदामः. प्रत्येकत्रयं संख्यात्रयं एकैक गणं ट्रिप्लेट् सूचयति. एतद् कम्युनिकेशन् मध्ये सर्वं एवं सरलतरनिरूपणार्थम् उपयुज्यते. एतद् एतावत् त्यक्तव्यं 1001 सत्यम् एवम् यगणः एव एतेनापि निरूप्यते. प्राचीनतम उदाहरणं डीप् ब्रेन् सैकल् इत्यस्य यद् अस्माकं विज्ञाने सर्वम् उपयुज्यते तस्य. वयं पुनः अत्र प्रस्तारं प्रति गच्छामः. एतद् यद् लिखितं मया तस्य तत् प्रस्तारम् इति उच्यते. प्रस्तारः एतद् मार्जयामि. एतत् मार्जनात् पूर्वम् एतत् स्मरामः वयं वसन्ततिलकावृत्तम् इति उक्तवती अहम्. अत्र 14 अक्षराणि सन्ति आहत्य. मार्जयामि बोर्ड् आवश्यकम् इत्यतः. इदानीं 14 अक्षरात्मकः एकः प्रस्तारः, 8 अक्षरात्मकः वागर्थाव्यव सम्पृक्तौ इत्यत्र एकः प्रस्तारः च वयं लिखितवन्तः. ता वृत्तानि तेषां लक्षणानि सर्वं निरूप्य पिङ्गलः मौनं स्थातुम् अशक्ष्यत. किन्तु सः प्रश्नं कृतवान्, 14 अक्षराणां किञ्चित् वृत्तं वसन्ततिलकावृत्तम् इति अस्ति, 14 अक्षराणां कति प्रस्ताराः भवितुमर्हन्ति, सर्वं लेखितुं शक्नुमः वा, तत् लेखनविधानं कथम् इति प्रथमः प्रश्नः. एकः एषः प्रत्ययः. प्रत्ययः इत्युक्ते गणितप्रक्रियाः इति आरम्भे उक्तवती. प्रस्ताराणां लेखनं, प्रस्तारकोष्ठकानां सः प्रथमः प्रत्ययः. इदानीं वयं पिङ्गलस्य गणितप्रक्रियानां तत्र आरम्भे स्मः, आरम्भं कुर्वन्तः स्मः. कथं लेखनम् इत्यत्र पिङ्गलमहर्षिः सूत्राणि ददाति. द्विकौ ग्लौ, द्विकौ ग्लौ, मिश्रौ च पृथग्लमिश्राः वसवत्स्त्रिकाः इति सूत्राणि, प्रस्तारलेखनस्य सूत्राणि. द्विकौ ग्लौ इत्युक्ते किं वदति, प्रस्तारस्य या इदानीम् अहं 14 अक्षराणां प्रस्तारं लिखितवती. तस्य वृत्तस्य अनुगुणम् एक अक्षरस्य प्रस्तारं चेत्, प्रस्ताराः लेखनीयाः चेत् कति भवन्ति तत्र वृत्ते विद्यमानानि अक्षराणि एन् इति भवतु. वसन्ततिलकावृत्ते एन् इस् इक्वल् टु 14. एन् इस् इक्वल् टु 1 कृते किं किं भवितुमर्हति, एकं गुरु एकं लघु, तावदेव भवितुमर्हति. तद्विकौ ग्लौ इति. इदानीं एन् इस् इक्वल् टु 2 इति भवति इति चिन्तयतु. एतत् कथं लेखनीयं, मिश्रौ च, एतद् मिश्रीकुर्वन्तु, एतद् द्विवारं लिखन्तु, GL GL यद् अवशिष्यते तत्र पृथक् ग्ल मिश्राः, ग्ल इति ग ल द्वयमपि अस्ति, पृथक् मिश्रीकुर्वन्तु, GG अर्धमर्धम् अर्धार्धम्. अत्र वयं एन् इस् इक्वल् टु 2 कृते अक्षरद्वयस्य छन्दसां कृते कति काम्बिनेशन्स् भवितुमर्हन्ति इति वयं दृष्टवन्तः. एतदेव यथा एव एन् इस् इक्वल् टु 3 कृते एतदेव पुनः द्विवारं लिखन्तु, GG LG GL LL GG LG GL LL पुनः अर्धं यावत् पृथक् ग्ल मिश्राः, GG GG LL LL आहत्य 8 प्रस्ताराः अभवन्, प्रस्तारकोष्ठकम् अस्य अत्र 8 प्रस्ताराः सन्ति. एवमेव एन् इस् इक्वल् टु 4 कृते एतद्
द्विवारं लिखित्वा पुनः जी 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 लेल् लेल् अहं लिखामि तद् यतः अग्रे आवश्यकं भवति किञ्चित् दीर्घं चेदपि अत्र पार्श्वे लिखित्वा स्थापयामि. एन् इक्वल् टु यत्र एन् अत्र एन् इत्युक्ते छन् तस्मिन् वृत्ते विद्यमानानाम् अक्षराणां संख्या. एतद् दृश्येत किल एतावत् लघु एतावत्पर्यन्तमपि आवश्यकं भवति अतः एतस्य जी पूर्वं यथा कृतं जी कृते ज़ीरो एल् कृते वन् च सब्स्टिट्यूट् वयम् एतत् कुर्मः चेत् अस्माभिः किं प्राप्यते इत्युक्ते एतत् सर्वम् अत्र विद्यमानाः अभियन्तारः तु अवश्यम् अभिजानीयुः एव ट्रूत् टेबल् इति सर्वं यत् वदामः. अत्र अङ्कानां वामतो गतिः इति संस्कृते वर्तते अतः एतत् एवं पठनीयं भवति बैनरि नम्बर् सिस्टं मध्ये वयं लिखामः चेत् एतद् ज़ीरो एतत् एवं पठित्वा वन् भवति टु सेवेन् इति आहत्य अष्ट सन्ति किल ज़ीरोतः सेवेन् आहत्य अष्ट अभवन् वयं शून्यतः आरम्भं कुर्मः गणनं तथैव तत्रापि आहत्य षोडश सन्ति शून्यतः पञ्चदशपर्यन्तम् इति गणनम्. इदानीं पुनः कञ्चन प्रश्नं पिङ्गलाचार्यः उत्थापितवान् अस्तु प्रतिवारं तथा प्रस्तारलेखनं न शक्यते इदानीं एन् इक्वल् टु फोर् पर्यन्तं तु किञ्चित् चिन्ता नास्ति वसन्ततिलकायां तु एन् इस् इक्वल् टु 14 लिखन्तः उपवेष्टुं न शक्नुमः. मह्यं कश्चन लघुभागः आवश्यकः उदाहरणार्थं मह्यम् इतः अहम् एतस्य अनन्तरं किम् इति ज्ञातुम् इच्छामि एतस्याः पङ्क्तेः अनन्तरं किम् अस्ति कथं ज्ञातुं शक्नोमि विना तस्य पूर्ण प्रकोष्ठ कोष्ठकस्य लेखनं विना इति पृष्टे तस्य एकः उपायः अस्ति तद् लिखामि जी एल् उदाहरणार्थं तत् स्वीकुर्वती अस्मि जि एल् एल् जि इति अस्ति अत्र प्रथमं एल् कुत्र लभ्य प्रथमं जि कुत्र लभ्यते इति इतः वामतः गन्तव्यं यत्र प्रथमगुरुः उपलभ्यते अत्र जि इत्युक्ते गुरुः एल् इत्युक्ते लघुः इति सर्वदा स्मरणीयं प्रथमगुरुः यत्र लभ्यते तत्र लघुना तद् एतत् करणीयं रिप्लेस् करणीयम् अवशिष्टं सर्वं तथैव लेखितुं शक्यते एल् एल् जि तदेव लब्धं वा एवम् अत्र आरम्भे एव गुरुः लब्धः अहम् अन्यद् उदाहरणं स्वीकरोमि अत्र एतत् स्वीकरोमि एल् जि जि एल् अत्र प्रथमगुरुः अत्र अस्ति अत्र एल् स्वीकरोमि अवशिष्टं तथैव लिखामि पृष्ठतः विद्यमानं गुरुणा रिप्लेस् करोमि यत्किमपि यावद्वा भवेत् गुरुः तत्र लिख्यते अग्रिमं लब्धं तत् सम्यक् अस्ति किल हा पुनः अत्र गुरुः लब्धः अत्रैव लब्धः अत्र लघुं लिखामि अवशिष्टं सर्वं तथैव लिखामि पुनः गुरुः अत्र अस्ति अत्र लघुं लिखामि अवशिष्टं तथैव अवतारयामि अत्र जि लिखामि तथैव प्राप्यमाणमस्ति खलु प्रथमगुरुः यत्र लभ्यते तत्र अधः लघुः लेखनीयः
अवशिष्टं तथैव लेखनीयं पृष्ठतः गुरुः लेखनीयः एवम् एवं रूपेण विना सम्पूर्ण प्रस्तारकोष्ठकस्य लेखनं वयम् एतत् प्राप्तुं शक्नुमः एवं प्रस्थानलेखनम् इति प्रस्तारलेखनम् इति एषः प्रत्ययः निरूपितः अस्ति एतस्य सूत्रम् अहं सम्यक् न ज्ञातवती प्रस्तारलेखनस्य सूत्रमेवमस्ति द्विकौ ग्लौ मिश्रौ च चत्वारि सूत्राणि सन्ति द्विकौ ग्लौ ग्ल गु ल इति द्वौ इति तौ मिश्रीकृतौ इति दर्शितं किल तथा पृथग्लमिश्राः वसवस्त्रिकाः इति चतुर्थम् अत्र एन् इस् इक्वल् टु त्रि कृते त्रिकस्य कृते वसवः भवन्ति वसवः इत्युक्ते अष्टवसवः नम्बर् यच्छति तद् सप् ऋषयः इत्युक्ते सप्त भवति एवं संस्कृते नामलिक्लेचर् किमपि अस्ति नम्बर् एव न वदामः वयं तेन निरूपयामः वसुः इत्युक्ते अष्ट ऋषयः इत्युक्ते सप्त एवं एतद् पिङ्गलछन्दस्सूत्रस्य सूत्रम् एवम् अनन्तरम् अग्रिमप्रश्नः उदेति अस्तु मम समीपे काचित् सङ्ख्या अस्ति अस्मिन् श्लोके एतादृशवृत्तस्य श्लोकपादस्य सङ्ख्या एतावदस्ति उदाहरणार्थं वसन्ततिलकावृत्ते हा चिन्ता ज्ञातम् वसन्ततिलकावृत्ते चतुर्दश अक्षराणि सन्ति इदानीं प्रश्नः कः इत्युक्ते चतुर्दश अक्षरयुक्तानि युक्तान् कति प्रस्थारान् वयं लेखितुं शक्नुमः कति काम्बिनेशन्स् भवन्ति इति प्रश्ने कृते किम् उत्तरं वयं ये दशमकक्षापर्यन्तमपि आगच्छति गिवन् कति काम्बिनेशन्स् भवन्ति इति पृष्टे फार् एन् इति अक्षराणां कृते तस्य उत्तरं 2n इति तावत् काम्बिनेशन्स् अत्र सर्वत्र दृष्टवन्तः एन् इस् इक्वल् टु 1 चेत् 2n इस् इक्वल् टु 2n 2 एन् इस् इक्वल् टु 2 चेत् 2² 4 2³ इस् इक्वल् टु 8 अष्ट काम्बिनेशन्स् अभवन् 2⁴ इस् इक्वल् टु 16 2 × 2 × 2 × 2 एवम् अत्र षोडशप्रस्ताराः भवन्ति एतावत्पर्यन्तं तु सरलं 2⁴ कथं ज्ञातव्यं तस्य कृते एकम् अल्गोरिदं विधानं पिङ्गलः क्रिस्तात् पूर्वं द्वितीयशतमाने लिखितवान् अस्ति तद् कथं कार्यं करोति इति पश्यामः इदानीं तिलकावृत्तस्य कति अग्रजानुजाः वसन्ततिलकायाः सन्ति इति पश्यामः नाम एन् इस् इक्वल् टु 14 चेत् प्रस्तारः सम्पूर्णं लिखित्वा वयं द्रष्टुं तावती सह नास्ति अतः कति कियद्भवति कति भवन्ति प्रस्तारकोष्ठके कति प्रस्ताराः भवन्ति इति पश्यामः तस्य सूत्राणि द्विरर्धे रूपे शून्यं द्विशून्ये तावदर्धे तद्गुणितम् इति चतुर्षु सूत्रेषु एतद्विधानं सः दत्तवान् अस्ति एन् इस् इक्वल् टु 14 खलु यदि सा संख्या अर्धं कर्तुं शक्या तर्हि कुर्वन्तु अर्धं कुर्वन्तु एतेन भागं कुर्वन्तु अनन्तरं द्विः लिखन्तु द्विः अर्धे अर्धं कर्तुं शक्ये द्वे लिखन्तु यदि न शक्यते तर्हि इदानीं न शक्यते डिवैड् न भवति अतः रूपे रूपः इत्युक्ते एवं बेससङ्ख्या इति वदामः किल हा आड् नम्बर्स् तथा चेत् शून्यं लिखन्तु तत् एतत् कृत्वा शून्यं लिखन्तु पुनः एतद् विभज्यते द्वयेन अतः अत्र किं लेखनीयं द्विः अर्धे पुनः रूपे शून्यम् एतदस्माकम् आवश्यकम् अग्रे पुनः द्विः अर्धे
इदानीं समाप्तं जीरो आगतं रूपे शून्यं पुनः एतद् एवम् अधस्तात् उपरि स्वीकरणीयं वा मतो गतिः इति तथा अनुसारेण अत्र लिखामि तद् एतद् अत्र लिखामि जीरो टु जीरो टु जीरो टु इदानीं सूत्रद्वयं निरूपितं द्विः अर्धे रूपे शून्यम् अग्रिमं द्विशून्ये तावदर्धे तद् गुणितम् इति यत्र यत्र शून्यं भवति इदानीम् एकम् इति सङ्ख्यां स्वीकृत्य वयं प्रक्रियायाः आरम्भं कुर्मः यत्र यत्र शून्यं भवति तत्र द्विः कुर्वन्तु इण्टु टु कुर्वन्तु यत्र यत्र अर्धं कृतं टु यत्र अस्ति तत्र अर्धं कृतमस्ति अस्माभिः तत्र तद्गुणितं कुर्वन्तु कस्याश्चित् सङ्ख्यायाः तद्गुणितम् इत्युक्ते तस्य स्क्वेर् तस्य तद्गुणितम् इति तावदर्धे तद्गुणितं यत्र यत्र अस्माभिः अर्धं कृतमस्ति तत्र तद्गुणितं कुर्वन्तु तथा न कृतं चेत् शून्यमस्ति चेत् तत्र द्विः कुर्वन्तु इण्टु टु कुर्वन्तु इति तथा कृत्वा पश्यामः का सङ्ख्या आगच्छति इति प्रथमं जीरो दृश्यते वा मम स्थितिः एतदस्ति वा जीरो अस्ति इत्यतः कृतवती इदानीं पुनः टु आगतं तर्हि मया स्क्वेर् करणीयं तेन एव तद्गुणितं करणीयं कृतवती चत्वारि आगतम् इदानीं पुनः जीरो अस्ति किं करणीयम् इण्टु टु करणीयं द्विः अर्धे किम् अभवत् सिक्स् अभवत् सारि एय्ट् अभवत् हा तद् एय्ट् अत्र स्वीकरोमि इदानीं नेक्स्ट् किम् अस्ति पुनः टु अस्ति अतः एय्ट् स्क्वेर् करणीयं 64 पुनः किमस्ति जीरो अस्ति इण्टु टु करणीयं 28 पुनः एतस्य स्क्वेर् करणीयम् एतस्य उत्तरं 16384 एतद् इदानीं ये आधुनिकमाध्यमे पठितवन्तः कदाचित् सरलम् एतदपि एकं विधानम् अल्गोरिदं तदा एव दत्तवान् अस्ति किल पिङ्गलमहर्षिः हा एतत् प्रायः डैरेक्ट् 2 पवर् 14 अन्वेषणस्य अपेक्षया सरलं भवेत् अभ्यासः क्रियते चेत् 2 × 2 × 2 × तथा करणस्य अपेक्षया एवं सङ्ख्या इति एषः प्रत्ययः एका सङ्ख्या अस्ति चेत् तत्र कति प्रस्ताराः भवन्ति इदानीं वसन्ततिलकासदृशाः प्रस्ताराः कति भवन्ति इत्युक्ते 16384 भवन्ति हा सर्वे न उपयुज्यन्ते किन्तु तावत् भवितुम् अर्हन्ति काम्बिनेशन्स् इति तेन तदा एव निरूपितं तस्य आवश्यकता नासीत् यानि प्रचलितानि वृत्तानि भवन्ति तानि निरूप्य मौनं स्थातुम् अशक्ष्यत् किन्तु एवं गणितप्रक्रियां सः दत्तवान् अस्ति तद् अस्माभिः द्रष्टव्यम् एवं चतुर्षु सूत्रेषु एतद् निरूपितमस्ति द्विरर्धे रूपे शून्यं द्विशून्ये तावदर्धे तद् गुणितम् इति एतदनन्तरम् अग्रिमः प्रत्ययः नष्टम् इति पूर्वं तु जनाः सिकतासु भूमौ सर्वं लिखन्ति स्म कश्चन वायुः आगतः एक प्रस्तारः गतः इदानीं पुनः पूर्वारभ्य लेखितुं शक्नोमि वा अहं तावती सह न नास्ति किं करणीयं यद् नष्टमस्ति तदेव अहं पुनः प्राप्तुम् इच्छामि कथं तद् शक्यते उदाहरणार्थम् अत्र n=4 एतस्मिन् प्रस्तारे अहं सप्तमं किमपि प्राप्तुम् इच्छामि n=4 प्रस्तारे अक्षरचतुष्टयात्मकस्य प्रस्तारे सप्तमं किञ्चित् अहम् अदृष्ट्वा तद् नास्ति नष्टमस्ति प्राप्तुम् इच्छामि कथं प्राप्तव्यम् इत्यस्य सूत्रद्वयेन सः निरूपितवान् अस्ति ल अर्धे सैके ग इति यत्र यत्र ल ग इति आगच्छति तत्र एल् जि इति वयं स्वीकर्तुं शक्नुमः इदानीम् एतद् मार्जयामि एतद् वेरिफिकेशन् निमित्तम् एतदेकं स्थास्यति हा
मम प्रस्तारः विनष्टः अस्ति इदानीम् अहं प्रस्तारकोष्टकतः केवलं सप्तमं प्रस्तारः कः इति ज्ञातुम् इच्छामि तर्हि किं करणीयं मया सप्तमः प्रस्तारः n = 4 इत्यत्र अहं सरलतर उदाहरणं स्वीकरोमि n = 4 इत्यत्र सप्तमः प्रस्तारः कः इति अत्र पुनः अर्धं कर्तुं शक्यते चेत् कुर्वन्तु अनन्तरं तत्र ल स्थापयन्तु ल अर्धं कर्तुं शक्यते चेत् कृत्वा तत्र ल स्थापयन्तु न शक्यते वा एकं योजयित्वा ग स्थापयन्तु ल अर्धे सैके ग अत्र न शक्यते अतः अहम् एकं योजयामि एकं ग स्थापयामि बै टू करणीयम् अर्धं करणीयं कर्तुं शक्यते कुर्वन्तु इति उक्तवती किल बै टू करणीयं किं भवति चत्वारि भवति नेक्स्ट् एतदर्धं कर्तुं शक्यते वा शक्यते अतः अत्र किं स्थापनीयं ल स्थापनीयं पुनः एतदर्धं कर्तुं शक्यते वा शक्यते तर्हि ल स्थापनीयं पुनः एतद् तावत्पर्यन्तं गन्तव्यं यावत्पर्यन्तम् अस्माकं सङ्ख्या वर्तते अत्रैव न स्थगनीयम् अस्माभिः इतोपि दीर्घः अस्ति चेत् तावद्दैर्घ्यं यावत् गन्तव्यं भवति पुनः एतत् शक्यते वा न शक्यते अतः पुनः वन् आगच्छति किं जि एतत् लिखामः चेत् अस्माकं सः प्रस्तारः आगच्छति एतद् अस्माकं वन् जि कृते ज़ीरो एतं स्थापितं चेदपि वयं वेरिफै कर्तुं शक्नुमः गुरु इत्युक्ते ज़ीरो लघु इत्युक्ते वन् तथा तावत् सम्यक् एतद् न भवति इति एवं स्वीकृतवन्तः सन्ति एकं विधं स्वीकृतं चेत् स्टाण्डर्ड् इति इण्टर्नेश्नल् स्टाण्डर्ड् इति स्वीकृतं चेत् तदेव अस्माभिः अनुसर्तव्यं भवति अतः तथैव स्वीकुर्वती अस्मि एतद् पुनः किम् एतद् जि एल् एल् जि एतद् बैनरी सिस्टम् मध्ये ये सिक्स् इति जानन्ति उल्टा पठितं चेत् ज़ीरो टु सिक्स् इत्युक्ते किं सेवेन्त् एतत् सप्तमम् एवम् अस्माभिः प्राप्तं प्रायः अत्र सप्तमं तदेव स्यात् तथा रिवर्स् एव स्वीकरणीयम् एतद् यथा कृतं चेदपि समानम् आगतं किन्तु वामतः एव दक्षिणतः एवमेव स्वीकरणीयम् एवं यदि कश्चन प्रस्तारः नष्टः अस्ति स्वीकरणविधानम् एवम् इति ल अर्धे सैके ग इत्यनेन सूत्रेण पिङ्गलमहर्षिः सूचितवान् अस्ति पुनः अस्तु तदा भवति इदानीम् अहं प्रस्तारं जानामि मह्यं सः प्रस्तारः प्रस्तारकोष्टके समग्रे कथमः इति ज्ञातव्यं वसन्ततिलकवृत्तमस्ति सः कथमः प्रस्तारः अस्ति इति मया ज्ञातव्यं चेत् तावद्दीर्घं कति 16,380 किमपि आगतं किल तावद् लिखित्वा गणयित्वा करणे मम समयः गच्छति तथा न कथं कृतं चेत् शीघ्रम् अहं प्राप्नोमि कथमे पङ्क्तौ सः प्रस्तारः अस्ति इति ज्ञातुं पुनः एकम् अल्गोरिदं दत्तवान् अस्ति पिङ्गलमहर्षिः तस्य नाम उद्दिष्टम् इति सः अपि कश्चन प्रत्ययः पिङ्गलाचार्येण निरूपितः तस्य तानि सूत्राणि एवं सन्ति प्रतिलोमगणं द्विर्लाद्यं ततो गि एकं जत्यात् इति कमपि उदाहरणं स्वीकुर्मः भवन्तः एव अपि वक्तुं शक्नुवन्ति अथवा अहमपि राण्डम्लि किमपि स्वीकरोमि एल् जि एल् एल् इति इदानीं प्रतिलोमगणं द्विर्लाद्यं प्रतिलोमं गन्तव्यं प्रथमम् आद्यं ल
यत्र लभ्यते ततः आरब्धव्यम्, अत्र आद्यं लतो अत्रैव लब्धम्, अन्य जी अस्ति चेत् नेक्स्ट् इति गन्तुं शक्यमासीत्। ल आद्यं यत्र लभ्यते तत्र द्विः करणीयम्, अत्र प्रथमं यल् अत्र लब्धं वन् वन् इत्यतः एव आरभ्यते, एकतः एव आरभ्यते। हा प्रथमं ल अत्र लब्धं मया द्विः क्रियते, इन्टु टु क्रियते। अनन्तरं यत्र ग लभ्यते तत्र इन्टु टु कृत्वा मैनस् वन् करणीयम् इति वदति। अस्तु, मम नेक्स्ट् अपि यल् एव अस्ति, अतः मम द्विः एव करणीयम्। एतस्य पुनः टु इन्टु टु कृतं चेत् फोर् अभवत्। इदानीं गुरु लब्धः, गुरु यत्र लभ्यते तत्र फोर् इन्टु टु कृत्वा मैनस् वन् करणीयं, सप्त अभवत्। पुनः एतत् लब्धम् करेक्ट् अभवत् वा? चतुर्दशतम् एवम्। एतत् सरलम् उदाहरणं, वसन्ततिलकवृत्तं कथमम् इति ज्ञातव्यं चेत् तदा दीर्घं भवति, तदा एतस्य उपयोगिता इतोपि अधिकतया ज्ञायते। मया कृत्वा दृष्टम्, अत्रापि कर्तुं शक्नोमि, कृत्वा पश्यामः चेत् वसन्ततिलकवृत्तं स्थापितमासीत् किल, तस्य संख्या 2933 भवति। तस्यां पङ्क्तौ वसन्ततिलकवृत्तं भवति, प्रस्तारकोष्टकस्य एतत्तमः प्रस्तारः सः भवति। एवम् एतत् उद्दिष्टं, कश्चन काचित् पङ्क्तिः दत्ता चेत्, कश्चन प्रस्तारः दत्ता चेत् सः कथमः इति दर्शनं। प्रतिलोमगणं, प्रतिलोमं गत्वा आद्यं यल्तः आरभ्य द्विः करणीयं, यत्र गुरुः लभ्यते तत्र इन्टु टु कृत्वा मैनस् वन् कृत्वा तथा तथा एव गन्तव्यम् अग्रे। एवम् इतोपि एकम् उदाहरणं स्वीकुर्मः, पर्याप्तम् अस्तु। अहं तद् उदाहरणरूपेण वदन्ती अस्मि, सर्वत्र एतदन्वेति समान अक्षराणां एकेन एकाधिकं छन्दं लभ्यते वा? चतुर्दश अक्षराणाम् आहत्य 16,000 कति सन्ति? नास्ति नास्ति, यद् एकमेव न, इतोपि कानिचन सन्ति, सर्वाणि 16,000 तावन्ति वृत्तानि न सन्ति। एवं गेयता सर्वम् आवश्यकं भवति किल, आमाम् एकाधिकं सन्ति, अहं नामानि न जानामि, स्मरामि, वृत्तरत्नाकरे नामानि अपि सन्ति, चतुर्दश अक्षरयुक्तानि कति छन्दांसि सन्ति, एवं सर्वं वृत्तरत्नाकरे अवश्यमस्ति। एवम् उद्दिष्टम् इति प्रत्ययः समाप्तः। पिङ्गलछन्दसूत् शास्त्रस्य अन्तिमं सूत्रं परेपूर्णम् इति यत्र अध्यायसमाप्तिः पाठसमाप्तिः उच्यते तत्र द्विः उच्यते इत्येतद् संस्कृतज्ञाः तु जानन्ति एव। तत्र परेपूर्णमिति इत्यस्य अर्थं हलायुधः एवं विवृणोति एकं मेरु प्रस्तारलेखनेन। एतद् बहवः अभिजानीयुः, अहं प्रथमम् एकं वन् लिखामि, पुनः द्वयं। परे पूर्णम्, एतद्द्वयम् एतद्वयोः पूर्णं करोमि, वन् प्लस् वन् करोमि टु, पार्श्वयोः एकमेव भवति सर्वदा, टु प्लस् वन् त्रि, पुनः टु प्लस् वन् त्रि, अन्ते एकमेव भवति, त्रि प्लस् वन् फोर् सिक्स् फोर्। परे परे एतयोः पूर्णं लिख्यते इति। एतस्य उपयोगः कः इत्युक्ते, मम समीपे अत्र चतुरक्षराणां 16 प्रस्ताराः सन्ति, अत्र गुरुत्रययुक्ताः प्रस्ताराः कति सन्ति इति मया ज्ञातव्यम्। गणनम् एकविधानं, तद् लिखितं पूर्णतः चेत् गणनं विना कथं लेखनीयम्? अत्र तु n = 4 कृते तदपि सरलमेव गणनमपि,
किन्तु यदि यथा यथा यन् मूल्यं वर्धते त्रयोदश चतुर्दश एवं सर्वं गणनमपि न शक्नुमः, वयं न लिखामः एव सर्वान् प्रस्तारान्। तर्हि कथं गणनीयम् इत्युक्ते, वयं काम्बिनेटरिक्स् मध्ये काम्बिनेशन्स् इति तदेव वदामः, एन् सि आर् इति यदुच्यते तस्य फार्मुला एन् सि आर् इति इक्वल् टु एवमस्ति। तद् एतेन मेरुप्रस्तारेण वयं प्राप्तुं शक्नुमः। इदानीं मया एन् इस् इक्वल् टु फोर् चतुरक्षरात्मकेषु प्रस्तारेषु कति गुरुत्रयात्मकाः प्रस्ताराः सन्ति इति मया ज्ञातव्यम्। एतद् एतत् ज़ीरो इति स्वीकुर्मः चेत् वन् टु त्रि फोर् फैव्, अहं क्रमसङ्ख्यां लिखितवती। एन् इस् इक्वल् टु फोर् किल, अत्र आगतम्, अत्र इतः अहं तत्र लिखितवती, स्थलं नास्ति इति। जी इस् इक्वल् टु त्रि, वन् एतत् ज़ीरोत् वन् फस्ट् सेकेण्ड् थर्ड् एवं टु, जी इस् इक्वल् टु त्रि, एतद् फोर् त्रि फोर् सि त्रि इस् इक्वल् टु फोर् एवम्। हा, एन्त् कालं जी त्रो एवं, लघु अपि तथैव, कति एल् त्रयम् अस्ति, एन् सि फोर् त्री फोर् सि त्रि एव भवति, तदपि फोर् सि त्रि इस् इक्वल् टु फोर् वयं जानीमः। अत्र अत्र इतः अपि द्रष्टुं शक्नुमः, जी त्रयं यत्र यत्र कति भवन्ति इत्युक्ते फोर् भवन्ति, वन् टु एरडु मूरु नाल्कु। एवं यावत् यावतां एन् वेल्यू यावदधिकं भवति तावद् कालम्स् अस्माभिः तावत्यः पङ्क्तयः रोस् अस्माभिः लेखनीयाः, तत्र गत्वा वयं एन् सि आर् प्राप्तुं शक्नुमः। आधुनिककाले वयम् एतस्य पास्कल् ट्रयाङ्गल् इति वदामः, जानन्ति एव सर्वेपि। सः तु 1960s मध्ये एतद् अन्विष्टवान्, पिङ्गलाचार्यः तावत् पूर्वम् अन्विष्टवान्। केवलं पिङ्गलाचार्यः न, अन्येपि बहवः अन्यान्यनागरीकतासु अपि स्वयमेव स्वतन्त्ररूपेण एतत् पास्कल् ट्रयाङ्गल् इति यद्वदामः मेरुम् अन्विष्टवन्तः सन्ति, किन्तु क्रेडिट् पास्कल् कृते गच्छति भवतु नाम। एवम् एवं वयं प्राप्तुं शक्नुमः एन् सि आर् काम्बिनेशन्स् काम्बिनेटरिक्स् मध्ये एतद् उपयुज्यते। इतोपि एकः उपयोगः इत्युक्ते, किमपि बैनोमियल् एक्स्प्रेशन्स् इति यद्वदामः, समीकरणानि एक्स्प्रेशन्स् लेखनसमये अस्माभिः बहु विग्रहः कर्तव्यः भवति, एक्स् प्लस् वै होल् स्क्वेर् इति कोटु किम्, एतत्तु सरलम्, एक्स् स्क्वेर् प्लस् टु एक्स् वै प्लस् वै स्क्वेर्। धन्यवादाः, अहम् इदं प्रथमतया एवं स्टेज् उपरि आगत्य कृतवती, कापि त्रुटिः जाता चेत् कृपया क्षाम्यन्तु सर्वे, बहवः ज्येष्ठाः सन्ति। धन्यवादाः, नमस्काराः।